वेलकम टू एपीजी पाठशाला। एपीजी पाठशालायाः कृते स्वागतम्। मम नाम चिर्रावूरि कृष्णानन्तपद्मनाभः। अहं राष्ट्रीयसंस्कृतसंस्थानस्य शृङ्गगिरिस्थस्य राजीव गान्धी परिसरस्य व्याकरणविभागे प्राध्यापकः। सर्वेभ्यः स्वागतम्। सम्प्रति वयं परिभाषेन्दुशेखरस्य स्वरविधौ व्यञ्जनमविद्यमानवत् निरनुबन्धकग्रहणे न सानुबन्धकस्य ग्रहणम् एवं तदनुबन्धकग्रहणे न अतदनुबन्धकस्य ग्रहणम् इति परिभाषाः पठामः। अस्य पाठस्य मुख्यांशाः वर्तन्ते स्वरविधौ व्यञ्जनमविद्यमानवत् इति परिभाषा। तत्र परिभाषायाम् अनुदात्तादेरै इत्यत्र अनुपपत्तिप्रदर्शनं वर्तते। अर्थात् अनुदात्तादेरै इति सूत्रेण यत् अनुदात्तादिप्रातिपदिकं तस्मात् ऐ विधीयते। मयूर कपोत इति न अनुदात्तादिः, ककारमकाररूपादिः तत्प्रातिपदिकरूपः शब्दः। अतः तस्मात् ऐ न सिद्ध्येत् खलु इति प्राप्ते स्वरविधौ व्यञ्जनमविद्यमानवत् इति परिभाषा। एवम् इयञ्च परिभाषा स्वरोद्देश्यकविधाव एव प्रवर्तते, न तु स्वरकर्मकविधौ इति। तथा राजदृशत् इत्यत्र दृशदां राजा राजदृशत् इति तत्र हल्स्वरप्राप्तौ व्यञ्जनमविद्यमानवत् इति परिभाषा अस्माभिः पठ्यते। एवं पूर्णगुणसुहितार्थसदव्ययतव्यसमानाधिकरणेन इत्यनेन तव्यस्य योगे विधीयमानः षष्ठीसमासनिषेधः तव्यत्यपि स्यात् इति तद्विषये। एवं दिव औत् इत्यत्र विद्यमानम् औत्वं प्रातिपदिकादेव न दिवुधातोः क्विपि तस्मादपि औत् स्यादिति। अनन्तरं तदनुबन्धकग्रहणे न अतदनुबन्धकस्य ग्रहणम् इति परिभाषायाः विचारं कुर्मः। तत्र यतो नावः इति सूत्रार्थः एवं रुदृशोऽङिगुणः इति सूत्रयोश्च विचारः करिष्यते। तदनुबन्धकग्रहणे नातदनुबन्धकस्य ग्रहणम् इति परिभाषा वर्णग्रहणे प्रवर्तते उत न इत्यादीन् विचारान् वयम् अत्र पाठे पठामः। पूर्वस्मिन् पाठे साम्प्रतिकाभावे भूतपूर्वगतिः इति एवं बहुव्रीहौ तद्गुणसंविज्ञानमपि इति एवमेव चानुकृष्टं नोत्तरत्र इति च तिस्रः परिभाषाः पठिताः। तत्र बहुव्रीहिः द्वेधा वर्तते, तद्गुणसंविज्ञानबहुव्रीहिः एवं अतद्गुणसंविज्ञानबहुव्रीहिः। तथा च अनुदात्तादेरै इत्यत्रापि बहुव्रीहिसमासः एव वर्तते। अतः प्रसङ्गसङ्गत्या पूर्वत्र बहुव्रीहिसमासः विचारितः एवम् इति कृत्वा तत्सम्बन्धी बहुव्रीहिसम्बन्धी अनुदात्तादेरै इति सूत्रार्थसम्बद्धविचारः अत्र क्रियते। स्वरविधौ व्यञ्जनम् अविद्यमानवत् इति परिभाषा। तस्याः परिभाषायाः स्वरोद्देश्यकविधित्वमेवेति एवं स्वरकर्मकविधौ न प्रवर्तते इति विचार्यते। एवं स्वरकर्मकप्रवृत्तौ के दोषाः इति महता प्रबन्धेन तत्र परिभाषेन्दुशेखरे विचारः कृतः।
तं विचारम् अत्र कुर्मः। ततश्च निरनुबन्धकस्य ग्रहणे न सानुबन्धकस्य ग्रहणम् इति तस्याः परिभाषायाः ज्ञापकं वामदेवाड्यड्यौ इति। एवमेव तदनुबन्धकग्रहणे न अतदनुबन्धकस्य ग्रहणम् इति परिभाषा च वर्तते। तस्याः अपि ज्ञापकं भवति वामदेवाड्यड्यौ इति सूत्रे ड्यत् ग्रहणमेव। एवञ्च एताः परिभाषाः वयं तिस्रः परिभाषाः पठामः। स्वरविधौ व्यञ्जनमविद्यमानवत्, ततः निरनुबन्धकस्य ग्रहणे न सानुबन्धकस्य, तदनुबन्धकस्य ग्रहणे न अतदनुबन्धकस्य इति। स्वरविधौ व्यञ्जनमविद्यमानवत् इति परिभाषां पठामः। अत्र अनुदात्तादेरै इति सूत्रेण ऐ प्रत्ययः विधीयते। कपोतानां समूहः कापोतं, मयूराणां समूहः मायूरम् इति उदाहरणम्। तस्य समूहः इत्यन्वर्तमाने अनुदात्तादेरै इति सूत्रेण ऐ प्रत्ययः। यच्च प्रातिपदिकम् अनुदात्तादि भवति तस्मात् प्रातिपदिकात् ऐ प्रत्ययः भवति इति। उदात्तत्वादयः धर्माः अज्निष्ठाः न हल्निष्ठाः। प्रकृते कापोतं मायूरम् इत्यादिषु ऐ अनुदात्तादित्वम् अस्ति चेदेव भवति। कपोत इति यत् प्रातिपदिकं तत्र ककारः आदिः वर्तते, न तु अज्वर्णः। तर्हि इदं प्रातिपदिकम् अनुदात्तादि कथं स्यात्? एवमेव मायूरम् इत्यत्रापि तस्य प्रातिपदिकस्य आदिः वर्णः मकारः, न तु अज्। एवञ्च अनुदात्तादेः ऐ इति ऐ कथं स्यात्? अतः इयं परिभाषा आरब्धा स्वरविधौ व्यञ्जनम् अविद्यमानवत् इति। अर्थात् स्वरस्य विधिः स्वरविधिः स्वरोद्देश्यकविधिः इत्यर्थः। तस्मिन् स्वरोद्देश्यकविधौ व्यञ्जनम् अविद्यमानवद् भवति इति प्रकृते बोध्यते। एवञ्च मायूरं कापोतम् इत्यत्र अनुदात्तादित्वरूप स्वरनिष्ठं धर्मम् आदाय अयं प्रत्ययः ऐ विधीयते इति हेतोः अत्र व्यञ्जनस्य अविद्यमानत्वम् उच्यते। एवञ्च कपोत इत्यत्र ककारस्य, मयूर इत्यत्र मकारस्य च अविद्यमानत्वम् उच्यते। तथा च इदं प्रातिपदिकम् अनुदात्तादिकं भवति, तस्मात् ऐ सिद्ध्यति। स्वरविधौ व्यञ्जनम् अविद्यमानवत् इति। एवं स्वरस्य विधिः स्वरविधिः स्वरोद्देश्यकविधिः इत्यर्थः अत्र बोध्यते। कपोतशब्दः उञ्छादिषु पठ्यते। उञ्छादीनां पाठेन उञ्छादीनाञ्च इत्यनेन तस्य अन्तोदात्तत्वं विधीयते। तर्हि अन्तोदात्तत्वं विधीयते चेत् अनुदात्तं पदमेकवर्ज्यम् इति सूत्रेण अवशिष्टं सर्वम् अनुदात्तं भवति। अर्थात् कपोत उञ्छादीनाञ्च इत्यनेन तकाराकारस्य उदात्तत्वे विहिते अवशिष्टं यत् अज्द्वयं ककार अकारः पकारात् ओकारश्च तदुभयमपि अनुदात्तं भवति। तथा च कपोत इति प्रातिपदिकम् अनुदात्तादि भवति। अनुदात्तादि कथं भवति? स्वरविधौ व्यञ्जनस्य अविद्यमानत्वात्, ककारस्य अविद्यमानत्वात्, तथा च कपोत इत्यस्य अनुदात्तादित्वे कापोतम् इति अनुदात्तादित्वनिबन्धन अयः सिद्धिः भवति।
तथा च कापोतं मायूरम् इत्यत्र पूर्वं या अनुपपत्तिरुक्ता ऐसिध्यभावः सा वार्यते। अस्याः परिभाषायाः ज्ञापकं भवति नोत्तरपदे अनुदात्तादावपृथिवी रुद्रपूषमन्थिषु इत्यत्र अपृथिवी इत्यादि पर्युदासः। पृथिव्यादिभिन्ने अनुदात्तादौ उत्तरपदे प्रकृतिस्वरः न इत्यनेन तेन सूत्रेण निषेधः उच्यते। इंद्राग्निभ्याम् इति उदाहरणम्। इंद्रश्च अग्निश्च इत्यस्मिन्नर्थे इंद्राग्नि इति प्रातिपदिकात् भ्यां प्रत्यये इंद्राग्निभ्याम् इति रूपम्। तत्र अनुदात्तादौ उत्तरपदे परतः प्रकृतिस्वरः न इति बोध्यते। अग्निशब्दः अंगेर्निर्नलोपश्च इत्यनेन अन्तोदात्तः। अन्तोदात्तः भवति चेत् शेषनिघातेन तत्र अकारः अनुदात्तः भवति। तथा च अनुदात्तादिप्रातिपदिकं भवति अग्नि इति। तथा च अनुदात्तादौ उत्तरपदे अग्नि इत्युत्तरपदे परतः इंद्र इत्यस्य प्रकृतिस्वरः यः प्राप्तः सः न इत्यनेन निषिध्यते। तत्र अपृथिवी इति उच्यते। पृथिवी इति उत्तरपदं यदा भवति तदानीं तत्र अनुदात्तादिः पृथिवी इति शब्दः कथं स्यात्? कुतः? पृथिवी इत्यत्र पकारः आदौ वर्तते। उदात्तत्वादयश्च धर्माः अज्निष्ठाः। तर्हि अपृथिवी रुद्रपूषमन्थिषु इत्यत्र पृथिवी रुद्र पूष मन्थि इति चतुर्ष्वप्युदाहरणेषु हलादित्वमेव वर्तते। हलादित्वम् अस्ति चेत् अज्निष्ठाः अनुदात्तत्वादयः धर्माः तत्र न भवितुमर्हन्ति। न भवितुमर्हन्ति चेत् तर्हि अनुदात्तादौ उत्तरपदे परे यः निषेधः उच्यते तस्य पर्युदासः अत्र उच्यते। अर्थात् पृथिव्यादिभिन्ने अनुदात्तादौ उत्तरपदे इति उच्यते। पृथिव्यादिषु पकारादित्वात् अनुदात्तादित्वाभावादेव निषेधे सिद्धे पर्युदासेन निषेधे सिद्धे पुनः अपृथिवी इत्यादि निषेधः व्यर्थः। व्यर्थीभूय स्वरविधौ व्यञ्जनमविद्यमानवत् इति ज्ञापयति। ज्ञापितायां तु स्वरविधौ अत्र पृथिवी इत्यादिषु पकारादीनाम् अविद्यमानवद्भावेन तत्र निषेधः न प्राप्नोति। यत् पर्युदासरूपः निषेधः न प्राप्नोति। यतः पृथिव्यादिभिन्ने अनुदात्तादौ उत्तरपदे प्रकृतिस्वरः न इति उच्यते। इदानीं पकारः असिद्धः अविद्यमानवत् भवति चेत् तथा च अनुदात्तादिः अस्ति इति कृत्वा निषेधे प्राप्ते पृथिव्यादिभिन्नस्यैव सः निषेधः पृथिव्यादेः न भवति इति स्वांशे चरितार्थः भवति। सः निषेधः पृथिव्यादिषु निषेधः उक्तः इति हेतोः एव द्यावापृथिवी इत्यत्र अयं निषेधः न भवति। यतः अत्र पृथिवी इति उत्तरपदम् अनुदात्तादि वर्तते। अनुदात्तादि अस्ति इति कृत्वा अनुदात्तादौ उत्तरपदे परतः प्रकृतिस्वरः न भवति इति निषेधः प्राप्नोति। प्राप्ते अपृथिवी रुद्रपूषमन्थिषु इति कथनेन अयं निषेधः न भवति। पृथिवी इत्यादिषु हलादित्वादेव निषेधे पर्युदासः व्यर्थः खलु इति चेत्
हलादित्वादेव निषेधः सिद्धश्चेत् तर्हि सः परिदासः व्यर्थः, व्यर्थीभूय ज्ञापयति परिभाषां ज्ञापयति चेत् स्वरोद्देश्यकविधौ व्यञ्जनम् अविद्यमानवत् इति। अतः द्यावा पृथिवी इत्यत्र स्वरे प्राप्ते परिदासः चरितार्थः भवति। किञ्च इयं परिभाषा धर्मिग्राहकमानात् स्वरोद्देश्यकविधावेव प्रवर्तते। अर्थात् धर्मी न्यायः तद्ग्राहकं ज्ञापकम् अपृथिवी इत्यादि परिदासः। एवञ्च अपृथिवी इत्यादिषु अपृथिवी रुद्रपूषमन्थिषु इत्यत्र सर्वत्रापि चतुर्ष्वपि उदाहरणेषु पकारः आदिः वर्तते। एवं स च हल्। एवमेव इतरेषु त्रिष्वपि रुद्रपूषमन्थिष्वपि हलादित्वमेव वर्तते। किञ्च तत्र विधीयमानः निषेधः अपि स्वरोद्देश्यकतया वर्तते। अनुदात्तादौ उत्तरपदे परतः प्रकृतिस्वरः न इति खलु तत्र निषेधः उच्यते। एवञ्च तत्र स्वरोद्देश्यकविधिरस्ति इति हेतोः यत्र स्वरोद्देश्यकविधिर्भवति तत्रैव स्वरविधौ व्यञ्जनम् अविद्यमानवत् इति परिभाषा प्रवर्तते। स्वरकर्मकविधयः वर्तन्ते शतुरनमो नद्यजादी इति। एवं अचः कर्तृयकी इत्यनेनापि स्वरः विधीयते। किन्तु एते स्वरकर्मकविधयः तत् कथम् इति चेत् प्रकृते उच्यते। अनुं यः शत्रुप्रत्ययः तदन्तात् अन्तोदात्तात् परा नदी उदात्ता इति शतुरनुमो नद्यजादी इति सूत्रस्य अर्थः। अर्थात् अच्छारावं प्रथमा जानति कृण्वते इत्यादिषु उदात्तत्वं सिद्ध्यते। जानति इत्यत्र जानत् इति शत्रन्तं, तदन्तात् अन्तोदात्तात् परा नदी इत्युक्ते ङी प्रत्ययः क्रियते। यतः शत्रुप्रत्ययः उगित्, उगित्वात् ङीप्, तथा च सः ङी प्रत्ययः उदात्तः भवति जानति इत्यत्र। एवमेव कृण्वते इत्यत्रापि कृण्वत् इति शत्रन्तं प्रातिपदिकं, तस्मात् परस्य प्रत्ययस्य एकारस्य उदात्तता विधीयते। इदानीम् अन्तोदात्तात् परा नदी उदात्ता इति उच्यते। जानत् इत्यत्र तकारः अन्ते वर्तते, तर्हि अन्तोदात्तत्वं नास्ति। एवमेव कृण्वते इत्यत्रापि कृण्वा इति अजन्तं भवति, कृण्वत् इति शत्रन्तं वर्तते। एवं यत् शत्रन्तं तत् न अन्तोदात्तं, यतः उदात्तत्वादयः अज्निष्ठाः। तर्हि इदानीम् अनेन सूत्रेण किं विधीयते? अनुं यः शत्रुप्रत्ययः तदन्तादन्तोदात्तात् परा नदी उदात्ता इत्यनेन उदात्तत्वं विधीयते। प्रकृते च तस्य यदि शत्रुप्रत्ययः यः वर्तते तस्मात् परस्य प्रत्ययस्य उदात्तता विधीयते। इदानीम् उदात्तता विधीयते इति हेतोः इदं स्वरकर्मकविधानम्। अत्र किञ्चित् स्वरम् उद्दिश्य पुनः अन्यत् न विधीयते। स्वरोद्देश्यकविधिर्न, स्वरकर्मकविधिः। अन्तोदात्तात् शत्रुप्रत्ययान्तात् परा नदी उदात्ता इत्यनेन तत्र शत्रुप्रत्ययः हलन्तः, एवं स्वरविधौ व्यञ्जनमविद्यमानवत् इत्यनेन अविद्यमानोद्भावः। एवञ्च तथा सिद्धेपि ततः परा नदी उदात्ता इत्यनेन स्वरकर्मक
विधानं वर्तते इति हेतोः अत्र इयं परिभाषा न प्रवर्तते। एवं स्वरकर्मकविधावेव स्यात् तर्हि अविद्यमानत्वं स्यात् तर्हि अजादौ इत्युक्तम्। यतः या नदी अजादौ शत्रुरनुमो नद्यजादि इत्यनेन अजादिप्रत्ययस्यैव तत्त्वमुच्यते। यदि स्वरकर्मकविधावपि व्यञ्जनस्य अविद्यमानत्वं यदि स्यात् तर्हि अजादि इति व्यर्थं। कुतः? तत्रापि व्यञ्जनस्य अविद्यमानवद्भावे सर्वस्यापि अजादित्वसम्भवात्। अतः तत्र अजादि इति पदं व्यर्थम्। एवमेव अचः कर्तृयकी इति सूत्रेण धातोः कर्तृयकी परे आदिः उदात्तः लूयते केदारः स्वयमेव इति उच्यते। अजन्ताद्धातोः कर्तृयकी खलु आदिरुदात्तः इति उच्यते। तर्हि हलन्तेष्वपि अजन्तत्वमेव भवति। कुतः? हलन्तेष्वपि स्वरकर्मकविधावपि यदि इयं परिभाषा प्रवर्तेत तर्हि हलन्तधातुष्वपि अवश्यं व्यञ्जनानाम् असिद्धत्वं वक्तव्यं। तथा च व्यञ्जनानाम् असिद्धत्वे अजन्तत्वात् अजन्त अचः इति विशेषणम् अव्यावर्तकं स्यात्। अतः तद्व्यर्थीभूय इयं स्वरकर्मकविधौ न प्रवर्तते इति नियमयति। एवमेव स्वरोद्देशकविधि विषये एव इयं प्रवर्तते इत्युक्तं। तस्यैव उदाहरणान्तरं राजवती इत्यत्र अन्तोवत्याः इति स्वरः, अर्थात् नलोपसुप्स्वरसंज्ञातुग्विधिषु कृति इति सूत्रेण स्वरे कर्तव्ये नलोपः असिद्धः। तथा च अन्वति इति प्रातिपदिकं भवति। यतः राजन् शब्दात् मतु प्रत्यये राजन्वत् इति जाते राजन् मत् इति स्थिते वत्वे राजन्वत् इति जाते उगितश्च इति ङेपि राजन्वती इति भवति। किन्तु तत्र नलोपः कृतः, तदानीं राजवती इति वर्तते। किन्तु स्वरे कर्तव्ये नलोपस्य असिद्धत्वात् इदानीम् अन्वति इति वर्तते, न तु अवति इति। अतः स्वरः न भवति। स्वरकर्मके विधावपि अविद्यमानवद्भावे नकारस्य अनेन अविद्यमानवत्वे तु स्वरः स्यात्। एवञ्च उदश्वित्वान् इत्यत्रापि मतु उदात्तता स्यात्। ह्रस्वनुड्भ्यां मतुप् इति सूत्रेण ह्रस्वान्ताद् अन्तोदात्तात् परः मतुप् उदात्तः इति उदात्तत्वं विधीयते। यदि उदश्वित् इत्यत्र तकारस्य अविद्यमानत्वं स्यात् तर्हि सर्वदा ह्रस्वान्तत्वमेव अस्ति इति कृत्वा तत्रापि उदात्तता स्यात्। उच्चैरुदात्तः इति सूत्रे भाष्ये कैयटः इत्थम् उक्तवान्, इयं परिभाषा पृथक् नावश्यकी, स्वत एव हलः अनुदात्तत्वं भवतु। अनुदात्तत्व अजुपरागवशादेव तदनुवादेन वा कार्यविधाने न कश्चिद् विशेषः। अर्थात् यत्र अनुदात्तत्वम् उदात्तत्वं वा धर्मः वर्तते तत्र तदुपरागः हल्षु सम्भवति इति। अथवा गतिरपि व्यञ्जेरर्थः विविधं गच्छति अजुपरागवशात् इति व्यञ्जनम् इति अर्थान्तरमपि उक्तम्। अयमर्थः पर्यायान्तरेण भाष्यकारेण अभिहितः। उपरागश्च पूर्व पर अच् सन्निधानेपि परेण अच हलः भवति न तु पूर्वेण इति। एवं सन्निहितेन अच हलः अपि उदात्तादिवत् अवभासात् व्यञ्जने उदात्तादिधर्माणाम् आरोपेण कार्यसिद्धिर्भवति इति कृत्वा एषा परिभाषा नावश्यकी इति। एवञ्च अचां मध्ये यः हल् भवति तत्र हलि अजुपरागः भवति, अतः तत्वेन एव गृह्यते। तथा च
तदर्थम् इयं परिभाषा नापेक्ष्यते इति। एवं राजदृशत् इत्यत्रापि अनुपपत्तिः प्रदर्श्यते। स्वरानुद्देश्यके विधौ हल्स्वर विधौ हलः यत्र स्वरः प्राप्नोति तद्विधौ स्वरविधौ व्यञ्जनम् अविद्यमानवत् इति परिभाषा न प्रवर्तते। तत् कथम् इति चेत् दृषदां राजा राजदृशत् इति रूपं राजदन्तादिषु परम् इत्यनेन राजशब्दस्य पूर्वनिपातः। यत् परभूतं राजा इति प्रातिपदिकं तस्य पूर्वप्रयोगः। एवञ्च समासस्य इति सूत्रेण अत्र अन्तोदात्तः कर्तव्यः। राजदृशत् इत्यत्र यदा राजन् शब्दस्य पूर्वनिपातः भवति तदानीं तकारस्य अन्ते स्थितिर्भवति। सः न अच्, सः अच् न भवति चेत् उदात्तात्वादयः धर्मः तत्र न भवितुमर्हन्ति। किञ्च अयं न स्वरोद्देश्यकविधिः, अतः स्वरविधौ व्यञ्जनमविद्यमानवत् इति परिभाषयापि निर्वाहः न। एवञ्च तत्र स्वरस्य सम्पादनार्थं हल्स्वरप्राप्तौ व्यञ्जनमविद्यमानवत् इति परिभाषा आश्रीयते। हलः स्वरः हल्स्वरः, हल्स्वरस्य हल्स्वरस्य हल्स् प्राप्तौ तस्य हल्स्वरस्य प्राप्तौ हल्स्वरप्राप्तौ इति। हलः स्वरः हलमुद्दिश्य स्वरस्य विधेयता वर्तते। यद्यपि समासः कृतः तथापि उद्देश्यविधेययोः समासः न प्रतिबन्धकः इति विशेषणं विशेष्येण बहुलम् इत्यादौ भाष्ये उक्तत्वात् अत्र विरोधः नास्ति। प्रकृते तकारस्य अविद्यमानत्वेन षकारात् अकारः उदात्तः। अर्थात् राजदृशत् इत्यत्र दृषदां राजा राजदृशत् इत्यत्र तकारस्य अविद्यमानत्वं वर्तते। कुतः? तकारस्य सम्प्रति स्वरः प्राप्नोति। यतः समासस्य अन्तः उदात्तः इति उच्यते। प्रकृते राजदृशत् इति समासे अन्तः तकारः, तस्य स्वरे प्राप्ते तस्य अविद्यमानत्वात् ततः पूर्वत्र विद्यमानस्य अकारस्य उदात्तता सिद्ध्यति इति। अत्र च ज्ञापकं भवति यतो नावः इति सूत्रेण विधीयमानः नौ प्रतिषेधः। यत्प्रत्ययान्तस्य द्व्यचः आदिः उदात्तः भवति इति तस्य अर्थः नावं विना इति। युञ्जन्त्यस्य काम्या इति कमधातोः णिङ् कमेर्णिङ् इत्यनेन। एवम् इदानीम् अजन्तम् अचो यत् इत्यनेन यत्प्रत्ययः। एवञ्च नेरनिटि इति सूत्रेण निलोपः नित्वात् उपधावृद्धिः। काम्या काम्या तस्मात् टापि काम्या इति वर्तते। अत्र यत्प्रत्ययान्तं यत् द्व्यचकं वर्तते काम्या इति तस्य आदिः ककाराकारस्य उदात्तता विधीयते। एवं नौ शब्दात् नवयो धर्म विषमूलमूल सीतातुलाभ्यस्तार्यतुल्य प्राप्यवध्यानाम्य समसमितसम्मितेषु इति सूत्रेण यत्प्रत्ययः विधीयते। एवञ्च नावातार्यं नाव्यम् इति रूपं भवति। तथा च अत्र नाव्या इत्यत्र यः नकारः तत्र सः हल् वर्तते। एवञ्च यदि हलादिर्वर्तते नाव्यम् इत्यत्र आदिः नकारः वर्तते सः अच् न भवति इति हेतोः अविद्यमानवद्भावे अर्थात् यत्प्रत्ययान्तस्य द्व्यचः आदिः उदात्तः नाव्या इति द्व्यचकं तस्य आदिः उदात्तः इत्युक्ते नकारस्य उदात्तता स्यात्। किन्तु नकारस्य अच्त्वात् तस्य स्वरस्य प्राप्तेरेव अभावात् नौ प्रतिषेधः व्यर्थः व्यर्थीभूय इमां परिभाषां ज्ञापयति। एवं च ज्ञापितायां किं भवति? नकारस्य अविद्यमानवद्भावेन आकारस्य स्वरे प्राप्ते नौ प्रतिषेधः स्वांशे चरितार्थः भवति। प्रतिषेधं विनापि निषेधे सिद्धे सः प्रतिषेधः व्यर्थः सन् परिभाषां ज्ञापयति। ज्ञापितायां तु स्वरे प्राप्ते परयुदासः सार्थकः। किन्तु
प्रकृते प्रयोजनान्तरम् उच्यते। दन्त्यसाम्यात् नकारस्य लुकारः भवतु तर्हि सति प्रयोजने न ज्ञापकम्। अर्थात् नौ इत्यत्र नकारस्य दन्त्यसाम्यं वर्तते, तथा च तादृशः दन्त्यस्थानिकः लुकार एव भवतु, कथं ज्ञापकता इति चेत् यदि लुकारः नकारस्य स्थाने स्यात् तर्हि त्र्यच्कत्वं स्यात्। यदि त्र्यच्कत्वं स्यात् तर्हि द्व्यच्कत्वस्य विनाशः वर्तते। तर्हि द्व्यच्कत्वस्य विनाशे सति अत्र सन्निपातपरिभाषा विरोधः स्यात्। कुतः? द्व्यच्कत्वन्निमित्तीकृत्य अयम् अत्र नकारस्य स्थाने कश्चन वर्णः आदेष्टव्यः। स च यदि तृतीयः अच् भवति चेत् तर्हि द्व्यच्कत्वन्निमित्तीकृत्य जायमानः सः आदेशः त्र्यच्कत्वं प्रति निमित्तं न स्यात्। अतः सन्निपातपरिभाषाविरोधात् इदं प्रयोजनं वक्तुं न शक्यं यत् दन्त्यसाम्यात् नकारस्य स्थाने लुकारः भवतु इति। तर्हि किं वक्तव्यम् इत्युक्ते अत्र हल्स्वरप्राप्तौ व्यञ्जनम् अविद्यमानवत् इति परिभाषायाः एव ज्ञापकत्वं न्याय्यम् इति। तदुक्तं भाष्ये आचार्यप्रवृत्तिर्ज्ञापयति भवत्येषा परिभाषा हल्स्वरप्राप्तौ व्यञ्जनम् अविद्यमानवत् इति। यदयं यतो नावः इति प्रतिषेधं शास्ति। एवं पूर्णगुणसुहितार्थसदव्ययतव्यसमानाधिकरणेन इत्यनेन षष्ठीसमासः निषिध्यते। अर्थात् पूर्णगुणसुहितार्थसदव्ययतव्य इत्यत्र निरनुबन्धकः तव्य इति शब्दः पठितः। एवञ्च तव्यत्तव्यानीयरः इति सूत्रेण तव्यत् तव्य अनीयर् इति त्रयः विधीयन्ते। एवं तर्हि अयं निषेधः केवलतव्यस्य वा तव्यतः वा इति चेत् सतां षष्ठः काकस्य कार्ष्ण्यम् इत्यादौ समासः न भवति। कुतः? निरनुबन्धकतव्यस्य अत्र ग्रहणात्। एवञ्च ब्राह्मणस्य कर्तव्यम् अत्रापि समासः षष्ठीसमासः न भवति। कुतः? अत्रापि अयं निरनुबन्धकः तव्यप्रत्ययः। किन्तु स्वस्य कर्तव्यं स्वकर्तव्यम् इत्यादौ निषेधः प्राप्नोति। कुतः? निरनुबन्धकस्य ग्रहणे न सानुबन्धकस्य इति। एवञ्च अत्रापि निषेधः प्राप्नोति। दिव औत् इत्यत्र औत्वं विधीयते। सुद्यौः इत्युदाहरणम्। अत्र दिव् इति प्रातिपदिकं निरनुबन्धकम्। एवञ्च निरनुबन्धकस्य तस्य ग्रहणे सति दिव औत् इत्यनेन वकारस्य औत्वे द्यौः सुद्यौः इति रूपम्। दिवुधातोः क्विप्रत्यये कृते अक्षद्युः इत्यादावपि एवम् अत्र औत्वं प्राप्नोति। अक्ष इत्युपपदपूर्वक दिवुधातोः क्विप् ऊठ् छोषोड् अनुनासिके च इति सूत्रेण विधीयते। सतुक्कस्य छस्य क्रमात् श ऊठ् एतावादेशौ स्तः अनुनासिके झलादौ किङिति इति तस्य अर्थः। अत्र ऊठ् प्रवृत्त्यनन्तरम् एकदेशविकृतन्यायेन तत्रैव औत् स्यात्। अतः उच्यते निरनुबन्धकग्रहणे न सानुबन्धकस्य ग्रहणम् इति। एवञ्च निरनुबन्धकस्य दिव् इति प्रातिपदिकस्यैव ग्रहणं दिवुधातोः क्विपि दिवु इति एतद् अयं सानुबन्धकः इति हेतोः अस्य ग्रहणं नास्ति। अतः औत्वं वार्यते। एवं तदनुबन्धकग्रहणे नातदनुबन्धकस्य ग्रहणम् इति परिभाषा प्रकृते उच्यते। यतो नावः इति सूत्रस्य यत्प्रत्ययान्तस्य द्व्यचः आदिरुदात्तः इत्यर्थः। कमुधातोः णिङि यत्प्रत्यये टापि यत्प्रत्ययान्तस्य द्व्यचः आदिरुदात्तः इत्यनेन अत्र उदात्तता भवति। तथा च काम्या इत्यत्र आकारः उदात्तः। एवं कृधातोः ण्यत्प्रत्यये रुहलोर्ण्यदित्यनेन उदात्तता प्राप्नोति। कुतः? यत्प्रत्यये यथा आदिः उदात्तः तद्वत् ण्यत्प्रत्ययेपि आदिः उदात्तः भवतु इति। रुदृशोङिगुणः इति सूत्रेण रुदन्तानां दृशेश्च गुणः स्यात्
अङि इति सूत्रस्य अर्थः। एवञ्च दृशधातोः लुङ्लकारे च्लिप्रत्यये च्लेस् सिज् इत्यनेन सिज्जादेशे प्राप्ते इरुतो वा इति सूत्रेण अङादेशः विधीयते। तथा च दृश् आ ति इति जाते अडागमे रुद्रशोङ्गिगुणः इति सूत्रेण गुणे अदर्शत् इति जाते अदर्शत् इति रूपम्। अयं गुणः चङ्यपि प्राप्नोति। एवञ्च यत्प्रत्ययान्तस्य द्यचः आदिरुदात्तः स इति ण्यदन्तस्यापि प्राप्नोति। एवम् अङि विधीयमानः गुणः चङ्यपि स्यात् इति प्राप्ते परिभाषाद्वयम् आरभ्यते। निरनुबन्धकग्रहणे न सानुबन्धकस्य तदनुबन्धकग्रहणे न अतदनुबन्धकस्य इति। अक्षद्युः इत्यत्र औत्वन्न भवति। कुतः? अयं निरनुबन्धकग्रहणे न सानुबन्धकस्य ग्रहणम् इति अनेन वार्यते। यतोहि निरनुबन्धकस्य उपलब्धिरस्ति चेत् सानुबन्धकस्य ग्रहणं नास्ति। दिविति निरनुबन्धकस्य प्रातिपदिकस्य उपलब्धौ क्विबन्त दिवु इत्यस्मान् निष्पन्नस्य ग्रहणं नास्ति। एवमेव तदनुबन्धकस्य अङः ग्रहणे सिद्धे चङि अतदनुबन्धकस्य गुणः न भवति। एवञ्च तदनुबन्धके अङि एव गुणः भवति, न अतदनुबन्धके चङि इति। अस्य अर्थः तदनुबन्धकग्रहणे न अतदनुबन्धकस्य ग्रहणम् इत्यत्र नयः षडर्थाः उक्ताः। एवञ्च अन्यश्च स च अनुबन्धः यस्य सः इत्यन्यार्थकनया समासः प्रकृते द्रष्टव्यः। तथा च अन्यश्च स च अनुबन्धः यस्य सः अतदनुबन्धकः। चङ् अन्यः सः अनुबन्धः यस्य सः इति तादृशः भवति। अर्थात् अङि यथा ङकारः वर्तते, सः ङकारः चङ्यपि वर्तते। एवं तदतिरिक्ततया चकारोऽप्यस्ति इति हेतोः अयं चङ् अतदनुबन्धकः, अतः अत्र अयं गुणः न भवति इति। अत्र च ज्ञापकं भवति वामदेवात् ड्यड्यौ इति। वामदेवशब्दात् ड्या ड्यत् इति प्रत्ययद्वयं विधीयते। ड्यप्रत्यये ड्यत्प्रत्यये वा उभयत्रापि डित्वात् टिलोपे वामदेव्या इति रूपं भवति। तर्हि डित्वं कुतः? या इति प्रत्ययः एव विधीयताम्। एवञ्च यस्येति च इत्यनेन अकारस्य लोपे सति वामदेव्या इति रूपं सिद्ध्यति। इति चेत् तथा न। ययतोश्चातदर्थे इति सूत्रेण ययतौ यौ तद्धितौ तदन्तस्य उत्तरपदस्य नयः गुणप्रतिषेधविषयात् परस्य अतः उदात्तः भवति इति अर्थः उच्यते। एवञ्च अत्र या इत्यनेन यतः ग्रहणं मास्तु, यत् इत्यनेन ण्यतः ग्रहणं मास्तु इत्येतदर्थं ड्या इत्यत्र यकारः, ड्यत् इत्यत्र डकारः। एवञ्च ड्या इत्यत्र डकारः, ड्यत् इत्यत्र डकारः। तत्र ययतोश्चातदर्थे इति सूत्रस्य उदाहरणं पाशानां समूहः पाश्य न पाश्य अपाश्य। अत्र पाशादिभ्यो यः इत्यनेन यप्रत्ययः, अयं निरनुबन्धकः। अतः अस्यैव अयं स्वरः भवति। ड्या इति प्रत्ययः अवामदेव्या इत्यत्र ड्या इति प्रत्ययः सः सानुबन्धकः, अतः तस्य ग्रहणं न। एवमेव ड्यन्त वामदेव्य इत्यस्य ग्रहणम् अनेन वार्यते। एवञ्च अत्र तर्हि कः स्वरः इति चेत् तत्पुरुषे तुल्यार्थतृतीयसप्तम्युपमानाव्ययद्वितीयाकृत्याः इति अव्ययपूर्वपदप्रकृतिस्वर एव भवति। एवमेव यत् इत्यनेन यतः विधीयमानः स्वरः ड्यतः न भवति। किञ्च इयं परिभाषा प्रत्ययाप्रत्यये साधारणस्थले प्रवर्तते। दिव उदिति सूत्रे भाष्ये दिव औत्वे धातुप्रतिषेधः इति वार्तिकं निरनुबन्धकपरिभाषया प्रत्याख्यातम्। एवञ्च यदि प्रत्ययाप्रत्यये साधारणतया यदि न प्रवर्तेत तर्हि अप्रत्ययभूत दिवरूप प्रातिपदिकस्थले
सञ्चारः भाष्यकृताम् असङ्गतः स्यात्। एवञ्च प्रत्ययाप्रत्ययसाधारणस्थले इयं परिभाषा प्रवर्तते इति। क्विबन्ते द्विधातुः सानुबन्धकः, प्रातिपदिकं तु निरनुबन्धकम्। एवञ्च उभयथापि प्रकृतिरूपमेव भवति दिव् इति, न तु प्रत्ययरूपम्। अतः इयं परिभाषा प्रकृतिप्रत्ययसाधारणस्थले प्रवर्तते इति तेन ज्ञायते। किञ्च इयं परिभाषा वर्णग्रहणे न प्रवर्तते। औङ् आपः इत्यत्र औङ् इत्यत्र ङकारः केवलम् उच्चारणार्थः, अर्थात् सः वर्णः तत्र नास्ति, निरनुबन्धकतया गृह्यते इति। एवञ्च अम् औट् शस् सु औ जस् इत्यत्र औकारः प्रथमाद्विवचनरूपः निरनुबन्धकः, औट् इत्यत्र टकारः सानुबन्धकः, तत्र प्रत्याहारसिद्धिरूपप्रयोजनमस्ति। एवञ्च औ निरनुबन्धकः प्रथमाद्विवचनरूपः वर्तते, एवम् औटः टित्वं वर्तते, एवम् औ निरनुबन्धकः प्रथमाद्विवचने एव इति स्यात्। अर्थात् औङ् इति यः निरनुबन्धकः वर्तते एव गृह्येत। तथा च निरनुबन्धकस्य औकारस्यैव प्रत्ययस्य शीभावः स्यात्। तथा च अत्र औटः शीभावः न स्यात्। अतः औङ् आपः इत्यत्रापि इयं परिभाषा यदि प्रवर्तेत तर्हि निरनुबन्धकस्य औकारस्य एव शीभावः स्यात्, एवं सानुबन्धकस्य औटः शीभावः न स्यात्। अतः इयं वर्णग्रहणे न प्रवर्तते। तथा जश्यसोः शिः इत्यत्र शस् तद्धितप्रत्ययः सः निरनुबन्धकः, यतः लशक्वतद्धिते इति सूत्रेण अतद्धितभूतस्यैव शकारस्य इत्संज्ञाविधानात्। तर्हि निरनुबन्धकस्य तस्य ग्रहणे सानुबन्धकस्य ग्रहणं न स्यात् खलु, अतः जसः ग्रहणं मास्तु इति चेत् तथा नास्ति। येन अनुबन्धेन निरनुबन्धकत्वं तदुच्चारणे एव इयं परिभाषा प्रवर्तते। प्रकृते शस् इत्यत्र उच्चारणं नास्ति, एवं सानुबन्धकत्वञ्च तद् उच्चारणे एव भवति। दिव इत्यत्र अनुबन्धोच्चारणं नास्ति। दिवु इति अनुबन्धो उकारेण अयं सानुबन्धकः, एवं तस्य प्रकृते उच्चारणं नास्ति। शस् इत्यत्र शकारः यद्यनुबन्धः तर्हि जश्यसोः इत्यत्र तस्य उच्चारणं न स्यात्। अतः येन अनुबन्धेन निरनुबन्धकत्वं तदनुच्चारणे एव इयं प्रवर्तते इति। यतो नावः इत्यत्र तकारोच्चारणं वर्तते, अतः रुद्रशोङ्गिगुणः इत्यत्र ङकारोच्चारणं वर्तते। अर्थात् येन अनुबन्धेन सानुबन्धकत्वं तत्र अन्यतर अनुबन्ध अनुच्चारणे एव द्वितीयपरिभाषा प्रवर्तते। अन्यतर अनुबन्धोच्चारणे एव तदनुबन्धकपरिभाषा प्रवर्तते। तथा च यतो नावः इत्यत्र यतः इति उच्चारितं, रुद्रशोङ्गिगुणः इत्यत्र ङकारः उच्चारितः, वनोरच इत्यत्र कस्यापि उच्चारणस्य अभावात् तत् सामान्यतया गृह्यते इति हेतोः वन् इत्यनेन ङ्वनिप् क्वनिप् वनिप् इति त्रयाणां ग्रहणं भवति इति। केचन एकानुबन्धग्रहणेन द्व्यनुबन्धकस्य ग्रहणम् इति पाठः इति वदन्ति। सः पाठः भाष्यसम्मतः न इति दूषितः।